मम नाम भव्या अहम चतुर्थ कक्षायां पठामि एकम कहानी लघु मित्रम लघु अपि वरम एक वनमस्ति वने एक सिंह निवासति सिंह गुहायां शयनं करोति एकदा एक मूषक गुहायां प्रविशति सः शरीरे इततः धावन्ति सिंह कुपदि वच सः मूषकान् निगृहाण तथा मूषकः भीतः मूषकः सिंहं प्रार्थयति भो महाराज कृपया मां न खादतु मम विमोचनं करोतु अग्रे अहं भवता सहायतां करिष्यामि इति सिंहः अस्ति वदति च लघु मूषकः मम सहायतां करिष्यामि पश्यामि इदानीं भवता विमोचनं करोमि इति मूषकः मूषकस्य विमोचनं करोति एकदा एक व्याघ्र जाल प्रसायते सिंह जाले पतति तदा सः उच्चैः गर्जति बहि आगमनार्थ प्रयत्नं करोति तत् गर्जन मूषकः शृणोति सा सिंहस्य समीपम् आगच्छन्ति जाले दन्ते करयति सिंह बंधमुक्त भवति धन्यवाद।